हैरण्यगर्भी तनुमविकलजीवात्मिकाम् आस्थितस्त्वं जीवत्वं प्राप्य माया गुणगणखचितो वर्तसे विश्वयोने। तद्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन चित्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिताहे त्वमेव। सत्त्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिः स तमसि रजसि प्रोद्धते दुर्निवारा। चित्तं तावद्गुणा च ग्रथितमिह मितस्तानि सर्वाणि रोद्धुं तुर्ये त्वय्येकभक्तिः शरणमिति भवान् हंसरूपी न्यगादीत्। सन्धिश्रेयांसि भूयांस्यपि रुचिभितया कर्मिणां निर्मितानि क्षुद्रानन्दाक्षसान्ताः बहुविधगतयः कृष्णतेभ्यो भवेयुः। त्वञ्चाचख्यातसख्ये ननु महिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदे केन वा स्यात्। त्वद्भक्त्या तुष्टबुद्धेः सुखमिह चरतो विच्युताशस्य चासाः सर्वासु सौख्यमय्यः सलिलकुहरहस्येव तोयैकमय्यः। सोऽयं खलु इन्द्रलोकं कमलजभवनं योगसिद्धीशकृत्याः नाकाङ्क्षत्ये ददास्ता स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः। त्वद्भक्तो बाध्यमानोऽपि च विषयरसैः इन्द्रियाशान्तिहेतोः भक्तैर्वाक्यरम्यमानैः पुनरपि खलु तैर्दुर्बलैर्नापि जय्यः। तप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारुप्रपञ्चं त्वद्भक्त्योगी तथैव प्रदहति दुरितं दुर्मदक्वेन्द्रियाणां। चित्तात्रिभावमुच्चैः वपुषि च पुलगं हर्षबाष्पञ्च हित्वा चित्तं शुद्ध्येत् कथं वा किमु बहुतपसा विद्यया वीतभक्तेः। त्वद्गादात्वादसिद्धाञ्चन सततमरीं मृज्यमानोऽयमात्मा चक्षुर्वत्तत्स्वसूक्ष्मं भजति न तु तदाप्यस्तया तर्ककोट्या। ध्यानं ते शीलयेयं समतनु सुखबद्धासनो नासिकाग्रन्यस्ताक्ष पूरगात्यैः जितपवनपतश्चित्तपद्मं त्ववाच्यम्। ऊर्ध्वाग्रं भावयित्वा रविविदुषिकिनः संविचिन्त्योपरिष्टात् तत्रस्तं भावये त्वां स जलजलधर श्यामलं कोमलाङ्गम्। आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहासस्यन्धार्द्रं कौस्तुभश्रीपरिगतवनमालोरुहाराभिरामं श्रीवत्साङ्गं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलं चारुस्निग्धोरुमम्भोरुह ललितपदं भावयेऽहं भवन्तं। सर्वाङ्गेष्वङ्गरङ्गत्कुतुकमिति मुहुर्धारयन् ईशसित्तं तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे। तत्रालीनन्दुचेतः परमसुखचित्तद्वैतरूपे वितन्वन् अन्यन्नो चिन्तयेयं मुहुरिति समुपारूढयोगो भवेयम्। इत्थं त्वद्ध्यानयोगे सति पुनरणिमाद्यष्टसंसिद्धयस्ताः दूरस्त्रिद्यादयोऽपि ह्यहमहमिकया सम्पदेयुर्मुरारे। त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदं नाद्रिये कामयेऽहं त्वामेव आनन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात्। त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।